देवी अपराध क्षमा स्तोत्रम न मंत्रम नो यंत्रम तदपि च न जाने स्तुतिमहो न चाह्वानं ध्यानं तदपि च न जाने स्तुतिकथाः न जाने मुद्रास्ते तदपि च न जाने विलपनं परं जाने मातः त्वदनुसरणं क्लेशहरणं विधेरज्ञानेन द्रविणविरहेणालसतया विधेयाशक्यत्वात् तव चरणयोर्याच्युतिरभूत् तदेतत्क्षन्तव्यं जननि सकलोद्धारिणि शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति पृथिव्यां पुत्रास्ते जननि बहवः सन्ति सरलाः परं तेषां मध्ये विरलतरलोऽहं तव सुतः मदीयोऽयं त्यागः समुचितमिदं नो तव शिवे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति जगन्मातर्मातः तव चरणसेवा न रचिता न वा दत्तं देवी द्रविणमपि भूयस्तव मया तथापि त्वं स्नेहं मयि निरुपमं यत्प्रकुरुषे कुपुत्रो जायेत क्वचिदपि कुमाता न भवति परित्यक्ता देवा विविधविधिसेवाकुलतया मया पञ्चाशीतेरधिकमपनीते तु वयसि इदानीं चेन्मातः तव यदि कृपा नापि भविता निरालम्बोलम्बो दरजननि कम्यामि शरणम् श्वपाको जल्पाको भवति मधुपाकोपमगिरा निरातङ्कोरङ्को विहरति चिरं कोटिकनकैः तवापर्णे कर्णे विशति मनुवर्णे फलमिदं जनः को जानीते जननि जननीयं जपविधौ चिताभस्मालेपः गरलमशनं दिक्पटधरः जटाधारी कण्ठे भुजगपतिहारी पशुपतिः कपाली भूतेशः भजति जगदीशैकपदवीम् भवानी त्वत्पाणी ग्रहणपरिपाटी फलमिदं न मोक्षस्याकाङ्क्षा भवविभववाञ्छापि च न मे न विज्ञानापेक्षा शशिमुखि सुखेच्छापि न पुनः अतस्त्वां संयाचे जननि जननं यातु मम वै मृडाणि रुद्राणि शिव शिव भवानीति जपतः नाराधितासि विधिना विविधोपचारैः किं वृक्षचिन्तनपरैर्न कृतं वचोभिः श्यामे त्वमेव यदि किञ्चन मय्यनाथे
Dhatse kripamuchitam ambaparam tavaiva. Apad sumagnaha smaranam twadiyam. Karomi durge karunanaveshi. Naita chatatvam mama bhavaye tha. Shudhatra sharta jananim smaranti. Jagadamba vichitramatra kim. Paripurna karunasti chenmai. Aparadha paramparaparam. Nahi mata samupekshate sutam. Matsavah pataki nasti. Papagni tvatsamanahi. Evam gnatva mahadevi. Yatha yogyam tatha kuru. Om.